शंभवे च पशुपतये च नमः रुद्राय च भीमाय च नमो देवदाय च धूमदेवदाय च नमः हंसे च हनीयसे च नमो व्रक्षेभ्यो वरिकेशेभ्यो नमस्काराय नमः संभवाय च मयोभवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पारजाय च पारजाय च नमः वितरणाय चोत्तरणाय च नमः तीर्थ्याय च पूज्य सत्याय च भिन्याय च नमः सिगत्याय च प्रभाजाय च नमः विकुंजलाय च क्षणाय च नमः कवर्धने च पुलस्तये च नमः हिरण्याय च प्रपद्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्भ्याय च गेह्याय च नमः हृदयाय निवेद्याय च नमः काट्याय च गर्वरिष्ठाय च नमः शुष्क्याहृत्याय च नमः पागुंसभ्याय च ईश्वाय नमः लोक्याय चोलभ्याय च नमः उपूर्याय च सूर्याय च नमः कर्ण्याय च कुरुगुरुमाणाय च विघ्नते च नमः विगते च प्रगते च नमः प्रतिभो गणस्पतिश्च भो नमो नमो वः कृतेभ्यो देवानां मूलेभ्यो नमो विचिन्वत्तेभ्यो नमः।